क्षयं परमं शिवम्। जयावहं जपं नित्यं क्षयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा शत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये शत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम्। ह्रां ह्रीं ह्रों सः शत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यमा सर्वशत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यमा सर्वशत्रुविनाशनं जयावहं जपं नित्यं क्षयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यमा सर्वशत्रुविनाशनं
जयावहम जपम नित्यम शयम परमम शिवम। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं शत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः। आदित्ये हृदयं पुण्यम्
शत्रु विनाशनम् जयामहं जपं नित्यं शयं परमं शिवम् जयावहं जपं नित्यं शयं परमं शिवम् ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः ॐ आदित्ये हृदयं पुण्यमा शत्रु विनाशनम् जयावहं जपं नित्यं शयं परमं शिवम् ॐ ह्रीं ह्रों सः सूर्याय नमः ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनम् जयावहं जपं नित्यं शयं परमं शिवम् ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनम् जयावहं जपं नित्यं शयं परमं शिवम् ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनम् जयावहं जपं नित्यं शयं परमं शिवम् ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनम् जयावहं जपं नित्यं शयं परमं शिवम् ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनम् जयावहं जपं नित्यं शयं परमं शिवम् ॐ ह्रां ह्रीं ह्रों सः सूर्याय नमः ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनम् जयावहं जपं नित्यं शयं परमं शिवम् ॐ ह्रीं ह्रों सः सूर्याय नमः ॐ आदित्ये
जयावहम् जपम् नित्यम् स्वयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम्। जयावहम् जपम् नित्यम् स्वयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम्। जयावहम् जपम् नित्यम् स्वयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम्। जयावहम् जपम् नित्यम् स्वयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम्। जयावहम् जपम् नित्यम् स्वयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम्। जयावहम् जपम् नित्यम् स्वयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम्। जयावहम् जपम् नित्यम् स्वयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यम् सर्वशत्रुविनाशनम्। जयावहम् जपम् नित्यम् स्वयं परमं शिवम्। ओ
जयावहं जपं नित्यं शयं परमं शिवम्। शत्रुविनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य शत्रुविनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य शत्रुविनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य शत्रुविनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य शत्रुविनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य शत्रुविनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य शत्रुविनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य शत्रुविनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य पुण्यमा
सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य हृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य हृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। ह्रां ह्रीं ह्रों सः सूर्याय नमः। ॐ आदित्य हृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपम् नित्यम् शयम् परमम् शिवम्। सर्वशत्रुविनाशनम्।
हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ॐ सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ॐ सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ॐ सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ॐ सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ॐ सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ॐ सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ॐ सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्। ह्रां ह्रीं ॐ सः सूर्याय नमः। ॐ आदित्ये हृदयं पुण्यमा सर्वशत्रु विनाशनं जयावहं जपं नित्यं शयं परमं शिवम्।